ॐ नमः शिवाय। श्री अमरनाथाष्टकम्। श्री शिवाय नमः। भागीरथी सलिलसान्द्रजटाकलापं शीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठति जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः सख्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्। भागीरथी सलिलसान्द्रजटाकलापं शीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः। संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः। संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः। सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोमसूर्या होतृभिरष्टतनुभिर्जगदेकनाथः। यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं। श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं। तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं। सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते। हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यं। भागीरथी सलिलसान्द्रजटाकलापं सीतांशुकान्तिरमणीयविशालभालं। कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं। शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः। संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः। सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोमसूर्या होतृभिरष्टतनुभिर्जगदेकनाथः। यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं। श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं। तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं। सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यं। भागीरथी सलिलसान्द्रजटाकलापं सीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं। शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं। तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं। सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यं। भागीरथी सलिलसान्द्रजटाकलापं सीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः सख्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यं। भागीरथी सलिलसान्द्रजटाकलापं सीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोमसूर्या होतृभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यं। भागीरथी सलिलसान्द्रजटाकलापं सीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोमसूर्या होतृभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्त यत्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्। भागीरथी सलिलसान्द्रजटाकलापं सीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम्। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम्। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्। भागीरथी सलिलसान्द्रजटाकलापं सीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिभं स्वतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिमूतमन्त्रैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः सख्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठ मदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यं मां पाहि पाहि भवतो मरनाथ नित्यम्।